वक्रतुण्डं एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरः विकटविघ्नराजकः धूम्रवर्णं बालचन्द्रं दशमस्तु विनायकः गणपतिं हस्तिमुखो द्वादशरे यजेन्द्ररम् ॐ गणपूज्य वक्रतुण्डं एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरः विकटविघ्नराजकः धूम्रवर्णं बालचन्द्रं दशमस्तु विनायकः गणपतिं हस्तिमुखो द्वादशरे यजेन्द्ररम् ॐ गणपूज्य वक्रतुण्डं एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरः विकटविघ्नराजकः धूम्रवर्णं बालचन्द्रं दशमस्तु विनायकः गणपतिं हस्तिमुखो द्वादशरे यजेन्द्ररम् ॐ गणपूज्य वक्रतुण्डं एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरः विकटविघ्नराजकः धूम्रवर्णं बालचन्द्रं दशमस्तु विनायकः गणपतिं हस्तिमुखो द्वादशरे यजेन्द्ररम् ॐ गणपूज्य वक्रतुण्डं एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरः विकटविघ्नराजकः धूम्रवर्णं बालचन्द्रं दशमस्तु विनायकः गणपतिं हस्तिमुखो द्वादशरे यजेन्द्ररम् ॐ गणपूज्य वक्रतुण्डं एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरः विकटविघ्नराजकः धूम्रवर्णं बालचन्द्रं दशमस्तु विनायकः गणपतिं हस्तिमुखो द्वादशरे यजेन्द्ररम् ॐ गणपूज्य वक्रतुण्डं एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरः विकटविघ्नराजकः धूम्रवर्णं बालचन्द्रं दशमस्तु विनायकः गणपतिं हस्तिमुखो द्वादशरे यजेन्द्ररम् ॐ गणपूज्य वक्रतुण्डं एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरः विकटविघ्नराजकः धूम्रवर्णं बालचन्द्रं दशमस्तु विनायकः गणपतिं हस्तिमुखो द्वादशरे यजेन्द्ररम् ॐ गणपूज्य वक्रतुण्डं एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरः विकटविघ्नराजकः धूम्रवर्णं बालचन्द्रं दशमस्तु विनायकः गणपतिं हस्तिमुखो द्वादशरे यजेन्द्ररम् ॐ गणपूज्य वक्रतुण्डं एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरः विकटविघ्नराजकः धूम्रवर्णं बालचन्द्रं दशमस्तु विनायकः गणपतिं हस्तिमुखो द्वादशरे यजेन्द्ररम् ॐ गणपति
पूज्य वक्रतुण्डं एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदर विकटविघ्नराजकः धूम्रवर्णं बालचन्द्रं दासमस्तु विनायकः गणपतिं हस्तिमुखो द्वादशरेन्द्रम्